ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवृत्तिनः प्रत्ययः अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 63तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 63 पाठे तत्र सर्वादौ उपसर्गादसमासेऽपि णोपदेशस्य इति सूत्रं पठितं। तत्र सूत्रस्य अर्थः दृष्टः। उपसर्गस्थात् निमित्तात् परस्य णोपदेशस्य धातोर्नस्य णः स्यात् समासे असमासे अपि इति। प्रणदति प्रणिनदति इति रूपद्वयं तत्र साधितं। ततश्च नाम प्रणदति इति तु उपसर्गादसमासेऽपि णोपदेशस्य इत्यस्य उदाहरणं भवति। प्रणिनदति इत्यत्र तु नेरगदनद इत्यादिना णत्वं भवति। ततश्च अर्धगतौ इति धातुः पठितः, तस्य याचनार्थोऽपि भवति। तस्य च अर्धति अर्धतः अर्धन्ति इत्यादीनि रूपाणि दृष्टानि। ततश्च लिटि कश्चन विशेषः दृष्टः। तत्र अतादे इत्यनेन अभ्यासस्य दीर्घे कृते सति ततः परं तस्मान्नुडुद्विहलः इत्यनेन उच्यते यत् द्विहलो धातोः दीर्घीभूतात् अकारात् परस्य नुट् स्यात् इति। अतः द्विहल्यः धातुः तस्मात् तस्य दीर्घीभूतात् आकारात् परतः नुडागमः भवति इति पठितम्। आनर्द आनर्दतुः इत्यादीनि तत्र रूपाणि साधितानि। ततश्च तत्र आर्दीत् इति लुङादिषु अन्यानि अपि रूपाणि साधितानि। तदनन्तरं नर्दगर्दशब्दे इति धातुद्वयं पठितं। तत्र उक्तं णोपदेशत्वाभावान् णः, नाम अत्र णोपदेशत्वं नास्ति अस्य धातोः इति कृत्वा प्रकृते अस्य नाम उपसर्गस्थात् निमित्तात् परतः विद्यमानस्य अस्य नकारस्य णत्वमपि न भवति। यतोहि उपसर्गादसमासेऽपि णोपदेशस्य इत्युक्तम्। णोपदेशज्ञानञ्च णोपदेशास्त्वनर्द इत्यादिश्लोकार्धेन भवत्येव। ततश्च तत्र प्रनर्दति गर्दति जगर्द इत्यादीनि रूपाणि साधितानि। एवं खलु। ततश्च तर्दहिंसायाम् इति धातुः पठितः। अस्य तर्दति ततर्द इत्यादीनि रूपाणि साधितानि। ततः कर्दकुत्सिते शब्दे इति तत्र धातुः पठितः। तस्य कर्दति च कर्द इत्यादीनि उदाहरणानि दृष्टानि। तत्र कुत्सिते कौक्षे अयं धातुः प्रयुज्यते। नाम कुक्षौ भवः यः शब्दः, कुत्सितः शब्दः तादृशशब्दार्थे इत्यपि स्पष्टता मूले एव कृता। ततः खर्ददन्तशौके इति धातुः अग्रिमः पठितः। दन्तशौकः इत्यस्य सर्पः इति अर्थः भवति। अतः सर्पस्तु न क्रिया, अतः सर्पस्य दशनक्रियाया
तस्मिन् अर्थे अथवा दंशनक्रियाया तस्मिन् अर्थे अयं धातुः प्रयुज्यते इति स्वारस्येन मूले उक्तं दंशनहिंसादिरूपायां दन्तशूकक्रियायाम् इत्यर्थः इति। अतः खर्दति च खर्द इत्यादीनि रूपाणि तत्र साधितानि। तदनन्तरम् इदितधातुद्वयम् अग्रे अस्माभिः पठितं। तत्र अति अधि नाम एकः अति इति धातुः, अपरः अदि इति धातुः। बन्धनार्थकः अयं धातुः भवति। अस्य नाम एतद्धातुद्वयस्य अन्तति आनन्त अन्दति आनन्द इत्यादीनि रूपाणि तत्तल्लकारेषु अस्माभिः सर्वाणि अपि साधितानि उक्तानि च इति। तत्र एतावान् विषयः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। खर्देति दन्तशूको दंशनस्वभावः सर्पः, दन्तशूको बिलेशयः इत्यमरः। बिलेशयः इत्यत्र अलुक् समासः। अस्तु, ननु सर्पस्य क्रियात्वाभावात् कथं धात्वर्थत्वम् इत्यतः दंशनेति। अति अदीति इदित्वान्नुं तदाह अन्ततीति आनन्देति अत आदेः इति दीर्घः। तस्मान्नुड् द्विहलः इति नुट् एवम् अन्दति आनन्देति नुट् आन्दीत् इति व्याख्यायाः अयं भागः स्पष्टः। एवञ्च अयं भुवादिप्रकरणस्य 63तमः पाठः अस्माकं क्रमे गतपाठः सम्पन्नः। अधुना तावत् 64तमः पाठः अथवा 64 पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। तत्र अग्रे धातुः अस्माभिः यः पठनीयः वर्तते सः धातुः भवति एवं। व्याख्याता तत्र इङ्गितं करोति। इदीति मूले पश्यामः चेत् इति परमैश्वर्ये इति इत्यस्ति। तत्र इदित् अयमपि धातुः। व्याख्याता कथयति परमैश्वर्यं परमेश्वरीभवनं परमेश्वरत्वस्य जायमानत्वं परमेश्वरीभवनम्। अपरमेश्वरः परमेश्वरः भवति, परमेश्वरीभवनम् एवं खलु। अग्रे कथयति इन्दति इति नाम इदित्वान्नुं मूले एकं क्रियापदं दत्तं खलु इन्दति। इदितोनुं धातोः इति इदित्वान्नुम् इत्यर्थः। सम्यक् इन्दति इन्दतः इन्दन्ति इन्दसि इन्दथः इन्दथ इन्दामि इन्दाव इन्दावः इन्दामः इति तत्र लटिरूपाणि भवन्ति। अग्रे कथयति इन्दाञ्चकारेति कथयति इजादेश्च इत्याम्। इजादेश्च गुरुमुतो नृच्छः अनुमागमानन्तरम् अयं धातुः गुरुमान् सम्पद्यते खलु। इजादिस्तु अस्ति एव, गुरुमान् अपि सम्पद्यते, अतः आमः अनुप्रयोगः भवति। अतः तदेव वेदाञ्चक्रे इत्यादिषु यथा प्रक्रिया पठिता तद्वदत्रापि प्रक्रिया भवति। सम्यक् आत्मनेपदत्वं न भवति इत्येव विशेषः। कुतः आम् प्रत्ययपदक्रियोनुप्रयोगस्य इत्यनेन उच्यते। यत् सूत्रमस्माभिः पठितं पूर्वम्। आम् प्रकृतिकः यः धातुः तद्धातोः सः धातुः यत्पदं यत्संज्ञकं प्रत्ययं लभते, अनुप्रयुक्तः धातुरपि तत्संज्ञकं प्रत्ययमेव लभते। अतः अत्र इति परमेश्वरीयधातुः इति परस्मैपदी धातुः वर्तते। पदिनः एव धातून् वयं पठन्तः स्मः इति कृत्वा प्रकृते तत्र तन्नाम अनुप्रयुज्यमानात् कृधातोः अपि परस्मैपदसंज्ञकः प्रयोगः एव भविष्यति। आत्मनेपदसंज्ञकः प्रयोगस्तु न भवति।
यदि आम् प्रकृतिकः एधधातुवत् आत्मनेपदी तदा अनुप्रयुज्यमानात् कृधातोः अपि आत्मनेपदसंज्ञकः प्रत्ययः एव भवति। एदहञ्चक्रे इत्यादीनि रूपाणि सिद्ध्यन्ति। यदि आम् प्रकृतिकः धातुः उभयपदी अस्ति तर्हि अनुप्रयुज्यमानात् धातोः उभयविधानि अपि रूपाणि स्युः। तादृशं स्थानम् एतावता नागतं। यदा आगमिष्यति उभयपदित्वस्य स्थानं तदा तत्रैव द्रक्ष्यामः। भवतु। एवं तर्हि क्रियः अनुप्रयोग इन्दाञ्चकार इन्दाञ्चक्रतुः इन्दाञ्चक्रुः इन्दाञ्चक्रुथ एवं खलु। इन्दाञ्चक्रतुः इन्दाञ्चकर एवं किल गुणः भविष्यति। ततः उत्तमपुरुषे इन्दाञ्चकार इन्दाञ्चक्रिव इन्दाञ्चक्रिम एवं रीत्या अत्र रूपाणि भवन्ति इति अवगन्तव्यम्। मध्यमपुरुषस्य एकवचने इन्दाञ्चकर्थ इति एवं खलु गुणः भविष्यति खलु धातोः। इन्दाञ्चकर्थ इति अत्र विशेषः द्रष्टव्यः। इन्दाञ्चकार चकार इत्यस्य रूपसिद्धिः ज्ञायते एव खलु। तत्र इन्दाम् एतावान् विषयः तु ज्ञातः खलु। नाम प्रथमपुरुषस्य एकवचने पश्यामः। यतोहि कृधातोः आत्मनेपदी प्रथमतया उपस्थितिः जाता वर्तते। परस्मैपदे प्रथमतया उपस्थितिः जाता वर्तते। पूर्वं तु अस्माभिः इन्दाञ्चक्रे इन्दाञ्चक्राते चक्रिरे इत्यादीनि क्षन्तव्यः। एदहञ्चक्रे एदहञ्चक्राते एदहञ्चक्रिरे इत्यादीनि रूपाणि साधितानि। कृधातुः परस्मैपदी तु अधुना सिद्धः वर्तते। विशेषेण अग्रे अधुना लब्धः वर्तते। विशेषेण तु अग्रे सः धातुः तनादिप्रकरणे पठिष्यते। तनादिप्रकरणे वा अथवा अस्मिन्नेव प्रकरणे वा अग्रे पठिष्यते कृधातुः। तनादिक्रिञभ्यः उः नैव प्रकरणान्तरे एव भवति कृधातुः। आम्, इदं कृधातुः तनादिरेव वर्तते। तस्य रूपाणि तनादिषु अन्ते अस्माभिः तत्र पठिष्यन्ते। तत्र लिटि तावत् नाम परस्मैपदे चकार चक्रतुः चक्रुः चकर्थचक्रतुः चक्रः चकरचकार चक्रिवचक्रम एवं रीत्या रूपाणि अग्रे पठिष्यन्ते। अतः तत्र यथा इदं चकार इति रूपमस्ति खलु, तत्र तदेव कृधातुः भवति। तस्य धातोः द्वित्वं भवति कृ कृ अ। अभ्यासस्य उरुदत्वं भवति। ऋवर्णस्य स्थाने अत् आगच्छति। कर् कृ अ हलादिशेषः क कृ अ कुहोश्चुः च कृ अ। तदनन्तरं णित्वात् वृद्धिः भवति ऋवर्णस्य आर् इति च क आर् अ चकार। अतः इन्दाञ्चकार इति प्रथमपुरुषस्य एकवचने रूपं भवति। चक्र अतुस् इत्यत्र यण् भवति। चक्रतुः इन्दाञ्चक्रतुः इन्दाञ्चक्र उस् इत्यत्र अपि यण् भवति। इन्दाञ्चक्रुः इन्दाञ्चक्र सिपः थल् प्रत्ययः भवति। इन्दाञ्चक्र थ इत्यवस्थायां सार्वधातुकार्धातुकयोः इत्यनेन गुणः भवति। ऋवर्णस्य स्थाने अर् इति गुणः भवति। अतः इन्दाञ्चकर्थ द्विवचने अथुस् प्रत्यये परतः यण् भवति। इन्दाञ्चक्रथुः बहुवचने च तत्र चक्र इति भवति। तत्र अ इति प्रत्ययः भवति खलु। चक्र अ नाम थ इत्यस्य स्थाने अ इति आदेशः भवति। अतः इन्दाञ्चक्र इति रूपं भवति। उत्तमपुरुषस्य एकवचने तत्र णलुत्तमो वा इत्यनेन विकल्पेन वृद्धिः भवति ऋवर्णस्य स्थाने। अतः पक्षे गुणः भवति। गुणस्य पक्षे चकर इन्दाञ्चकर। गुणाभावपक्षे इन्दाञ्चकार इति भवति। चक्रुचक्रम इत्यत्र तु वृद्धिरपि नास्ति यण् अपि नास्ति। अतः नाम गुणः अपि नास्ति यण् अपि नास्ति यत्किमपि नास्ति। इन्दाञ्चक्रुव इन्दाञ्चक्रम एवं रीत्या रूपाणि अत्र भवन्ति। अतः अग्रेपि कृधातोः अनुप्रयोगे किञ्चित् एते सामान्यतया अस्य रूपाणि बुद्धौ स्थापनीयानि। विशेषेण तु तनादिषु डुक्रियकरणे इति धातोः पठनवेलायां
अस्माभिः अस्य धातोः रूपाणि ज्ञास्यन्ते। सम्यक्। अतः पुनः सकृत् वदामि। इन्दाञ्चकार, इन्दाञ्चक्रतुः, इन्दाञ्चक्रुः, इन्दाञ्चकर्थ, इन्दाञ्चक्रथुः, इन्दाञ्चक्र, इन्दाञ्चकर, इन्दाञ्चकार, इन्दाञ्चक्रिव, इन्दाञ्चक्रिम इति। अत्र क्व क्व यण् भवति, क्वक्वचन गुणः भवति इति चेत् तदेव सार्वधातुकमपि इत्यनेन अपि सार्वधातुकं ङितवत् भवति इति कृत्वा तत्र द्विवचने बहुवचने च गुणः न भवति। एकवचने तु तत्र वृद्धिः प्रथमपुरुषे, उत्तमपुरुषे च मध्यमपुरुषे तु गुणः एव भवति इति। उत्तमपुरुषे विकल्पेन वृद्धिः भवति इति कृत्वा रूपद्वयं लभ्यते। अतः तद्वयम् अत्र इतः अग्रे अपि किञ्चित् बुद्धौ स्थापयामः। भवतु। भूधातोः अपि अनुप्रयोगः भविष्यति खलु। तर्हि भूधातोः अनुप्रयोगपक्षे कथं रूपाणि? तद् इन्दां बभूव, इन्दां बभूवतुः, इन्दां बभूवुः, इन्दां बभूविथ, इन्दां बभूवथुः, इन्दां बभूव, इन्दां बभूव, इन्दां बभूविव, इन्दां बभूविम। एवं किल। ततः तत्र अस् धातोः अनुप्रयोगे इन्दामास, इन्दामासतुः, इन्दामासुः, इन्दामासिथ, इन्दामासथुः, इन्दामासुः, इन्दामास मध्यमपुरुषस्य बहुवचने, उत्तमपुरुषस्य एकवचने इन्दामास, इन्दामासिव, इन्दामासिम। एवं रूपाणि। सम्यक्। अन्यानि रूपाणि न चर्चितानि, परन्तु वयं सकृत् वदामः। तत्र मूले अपि अन्यानि रूपाणि न उक्तानि, परन्तु वयं वदामः। नुमागमः तु सर्वत्र भविष्यत्येव। अतः लुटि इन्दिता, इन्दितारो, इन्दितारः, इन्दितासि, इन्दितास्थः, इन्दितास्थ, इन्दितास्मि, इन्दितास्वः, इन्दितास्मः। ततः लृटि इन्दिष्यति, इन्दिष्यतः, इन्दिष्यन्ति, इन्दिष्यसि, इन्दिष्यथः, इन्दिष्यथ, इन्दिष्यामि, इन्दिष्यावः, इन्दिष्यामः। लोट् इन्दतु, इन्दतात्, इन्दताम्, इन्दन्तु, इन्दतात्, इन्दतम्, इन्दत, इन्दानि, इन्दाव, इन्दाम। लङि आडागमः भविष्यति। आटश्चित्तेन वृद्धिश्च। एवं खलु। अतः ऐन्दत्, ऐन्दताम्, ऐन्दन्, ऐन्दः, ऐन्दत्तम्, ऐन्दत्त। एवं खलु। ततः ऐन्दम्, ऐन्दम्, ऐन्दाव, ऐन्दाम इति। सम्यक्। तद् विधिलिङ्गलकारे इन्देत्, इन्देताम्, इन्देयुः, इन्देः, इन्देत्तम्, इन्देत, इन्देव, इन्देयम्, इन्देव, इन्देम। सम्यक्। आशीर्लिङ्गि इन्द्यात्, इन्द्यास्ताम्, इन्द्यासुः, इन्द्याः, इन्द्यास्तम्, इन्द्यास्त, इन्द्यासम्, इन्द्यास्व, इन्द्यास्म। लुङ्लकारे ऐन्दीत्, ऐन्दिष्टाम्, ऐन्दिषुः, ऐन्दीः, ऐन्दिष्टम्, ऐन्दिष्टा, ऐन्दिषम्, ऐन्दिष्व, ऐन्दिष्म। सम्यक्। लृङ्लकारे कथम्? ऐन्दिष्यत्, ऐन्दिष्यताम्, ऐन्दिष्यन्, ऐन्दिष्यथः, नैव ऐन्दिष्यः, ऐन्दिष्यतम्, ऐन्दिष्यत, ऐन्दिष्यम्, ऐन्दिष्याव, ऐन्दिष्याम। सम्यक्। एवं रूपाणि अत्र भवन्ति। इदानीम् अग्रे बिन्दधातुः वर्तते। कथयति? तत्र मूले कथयति बिदि अवयवे इति। सम्यक्। तर्हि तत्र इदित्वान्नुम् इत्याह बिन्दतीति नाम नुमागमः भवति। सम्यक्। तत्र कथयति नाम कः अर्थः उक्तः? बिदि अवयवे इत्यर्थः उक्तः खलु। अतः तत्र कथयति ननु अवयवस्य अक्रियारूपात्, अक्रियारूपत्वात् कथं धात्वर्थम् इत्यतः अवयं करोति, अवयवं करोति इत्यर्थः। एवं खलु। यतोहि अवयवः क्रिया न भवति। अवयवः तु कर्म वा भवितुम् अर्हति, प्रसङ्गानुरोधेन कर्ता वा भवितुम् अर्हति, क्रिया तु नास्ति। अतः अवयवं करोति इति अर्थः वस्तुतः वर्तते इति भावः। सम्यक्। तत्र मूले कथयति पवर्गतृतीयादिः नाम
पवर्गस्य तृतीयवर्णः प फ ब ब बकारादिः इत्यर्थः। बिन्दति। तर्हि कथं रूपाणि? बिन्दति, बिन्दतः, बिन्दन्ति, बिन्दसि, बिन्दथः, बिन्दथ, बिन्दामि, बिन्दावः, बिन्दामः। सम्यक्। अग्रे लिटि। बिबिन्द, बिबिन्दतुः, बिबिन्दुः। एवं खलु? बिबिन्दिव, बिबिन्दथुः, बिबिन्द, बिबिन्द, बिबिन्दिव, बिबिन्दिम। एवं रूपाणि। लोटि। बिन्दिता, बिन्दितारो, बिन्दितारः, बिन्दितासि, बिन्दितास्थः, बिन्दितास्थ, बिन्दितास्मि, बिन्दितास्वः, बिन्दितास्मः। सम्यक्। लृटि। बिन्दिष्यति, बिन्दिष्यतः, बिन्दिष्यन्ति, बिन्दिष्यसि, बिन्दिष्यथः, बिन्दिष्यथः, बिन्दिष्यामि, बिन्दिष्यावः, बिन्दिष्यामः। लोटि। बिन्दतु, बिन्दतात्, बिन्दतां, बिन्दन्तु, बिन्द, बिन्दतात्, बिन्दतं, बिन्दत, बिन्दानि, बिन्दाव, बिन्दाम। एवं खलु? ततः अग्रे लङि। अबिन्दत्, अबिन्दताम्, अबिन्दन्, अबिन्दः, अबिन्दतम्, अबिन्दत, अबिन्दम्, अबिन्दाव, अबिन्दाम। विधिलिङि। बिन्द्यात्, बिन्द्यास्तां, बिन्द्यासो, बिन्द्याः, बिन्द्यास्तं, बिन्द्यास्त, बिन्द्यासं, बिन्द्यास्व, बिन्द्यास्म। एवं खलु? एवम् आशीर्लिङ्गे उक्तानि। इदानीं नैव विधिलिङ्गे वक्तव्यानि आसन्, परन्तु आशीर्लिङ्गः उक्तवान् अहम्। अस्तु, विधिलिङ्गः कथं? बिन्देत्, बिन्देतां, बिन्देरन्, बिन्देः, बिन्देथ, बिन्देयुः बहुवचने। बिन्देः, बिन्देतं, बिन्देत, बिन्देयं, बिन्देव, बिन्देम। अधुना आशीर्लिङ्गे बिन्द्यात्, बिन्द्यास्तां, बिन्द्यासो, बिन्द्याः, बिन्द्यास्त, बिन्द्यासं, बिन्द्यास्व, बिन्द्यास्म। लुङि। अबिन्दीत्, अबिन्दिष्टाम्, अबिन्दिषुः, अबिन्दीः, अबिन्दिष्टम्, अबिन्दिष्ट, अबिन्दिषम्, अबिन्दिष्व, अबिन्दिष्म। सम्यक्। ततः अनन्तरं तत्र लृङ्। अबिन्दिष्यत्, अबिन्दिष्यताम्, अबिन्दिष्यन्, अबिन्दिष्यः, अबिन्दिष्यतम्, अबिन्दिष्यत, अबिन्दिष्यम्, अबिन्दिष्याव, अबिन्दिष्याम। सम्यक्। अग्रे व्याख्याता कथयति गडीति, परन्तु ततः पूर्वं कथयति मूले भिदीति पाठानन्तरं। नाम बिदि इति दृश्यते खलु? अयं धातुः, अयं प फ ब भ, नाम पवर्ग चतुर्थादित्वेनापि दृश्यते। नाम पवर्गस्य यः चतुर्थः वर्णः भकारः, तदादित्वेनापि अयं धातुः क्वचित् दृश्यते। सम्यक्। तथा चेत् तदेव। तर्हि भिन्दति, भिन्दतः, भिन्दन्ति, भिन्दसि, भिन्दथः, भिन्दथ, भिन्दामि, भिन्दावः, भिन्दामः इत्यादीनि रूपाणि भविष्यन्ति। परन्तु दीक्षितेन तु बिदि इति एव पाठः अत्र स्वीकृतः वर्तते। भिदि इति पृथक्तया धातुः यदि स्वीक्रियते स्म तर्हि पृथक्तया संख्यामपि अत्र ददाति स्म, परन्तु चतुष्षष्टितमः धातुः बिदि इत्येव स्वीकृतः वर्तते। अस्तु, वयम् अग्रिमं धातुं प्रविशामः। अग्रे धातुः वर्तते गडिवदनैकदेशे इति। वदनं नाम मुखं, तस्य एकदेशः, एकदेशविशेषः। तत्र गडि नाम एकदेशविशेषः इत्येतस्मिन् अर्थे तत्र वदनैकदेशः नाम तादृशः वदनैकदेशः, तस्मिन् अर्थे अयं धातुः भवति इति उच्यते। तत्र किमुच्यते चेत् कथयति तत्क्रियायाम् इत्यर्थः। नाम इदानीं वदनैकदेशः तु क्रियात्वं न भजते खलु। वदनैकदेशः यः अस्ति सः क्रिया नास्ति। अतः तत्र वदनैकदेशे जायमाना काचित् क्रिया या तस्मिन् अर्थे अयं धातुः प्रयुज्यते। किमपि मुखे या कापि क्रिया भवतु,
तदर्थम् एषः धातुः शक्यः प्रयोक्तुं। सम्यक्। ततः रूपाणि मूले तु एकमेव रूपं गण्डति इति दत्तं वर्तते। अन्यानि रूपाणि अस्माभिः अत्र वक्तव्यानि वर्तन्ते। सम्यक्। आम्, इदित्वात् नुं भवति अत्रापि। अतः गण्डति गण्डतः गण्डन्ति, गण्डसि गण्डतः गण्डतः गण्डामि गण्डावः गण्डामः। लिट् जगण्ड जगण्डतुः जगण्डुः जगण्डिथ जगण्डथुः जगण्ड जगण्ड जगण्डिव जगण्डिम। सम्यक्। लुट् गण्डिता गण्डितारो गण्डितारः गण्डितासि गण्डितास्थः गण्डितास्थः गण्डितास्मि गण्डितास्वः गण्डितास्मः। ततः लृट् गण्डिता गण्डिष्यति गण्डिष्यतः गण्डिष्यतः गण्डिष्यन्ति गण्डिष्यसि गण्डिष्यथः गण्डिष्यथः गण्डिष्यामि गण्डिष्यावः गण्डिष्यामः। ततः लृटः अनन्तरं लुट् गण्डतु गण्डतात् गण्डतां गण्डन्तु गण्ड गण्डतं गण्डता गण्डानि गण्डाव गण्डाम। सम्यक्। लङ् अगण्डत् अगण्डताम् अगण्डन् अगण्डः अगण्डतम् अगण्ड अगण्डम् अगण्डाव अगण्डाम। सम्यक्। विधिलिङ्गि गण्डेत गण्डेतां गण्डेयुः गण्डेः गण्डेत्तं गण्डेत गण्डेयं गण्डेव गण्डेम। आशीर्लिङ्ग् गण्ड्यात् गण्ड्यास्तां गण्ड्यासु गण्ड्याः गण्ड्यास्तं गण्ड्यास्त गण्ड्यासं गण्ड्यास्व गण्ड्यास्म। लुङि अगण्डीत् अगण्डिष्टाम् अगण्डिषुः अगण्डीः अगण्डिष्टम् अगण्डिष्ट अगण्डिषम् अगण्डिष्व अगण्डिष्म। लृङि अगण्डिष्यत् अगण्डिष्यताम् अगण्डिष्यन् अगण्डिष्यः अगण्डिष्यतम् अगण्डिष्यत अगण्डिष्यम् अगण्डिष्याव अगण्डिष्याम। सम्यक्। मध्यमपुरुषस्य एकवचने अगण्डिष्यः इत्येव किल मया उक्तम्। अस्तु। आम्, इति गडिधातोः अपि रूपाणि दृष्टानि। मूले किमपि उच्यते। व्याख्यात्रा किमुक्तं गण्डति अगण्डीत् नाम रूपद्वयम् उक्त्वा समापितवान्। नाम अन्यानि रूपाणि तु अस्माभिः स्वयमेव वक्तव्यानि उक्तानि च। अस्तु। अग्रे किञ्चित् उच्यते। अत्र किमुच्यते इति चेत् तत्र व्याख्याता मूलं प्रति इङ्गितं करोति। अन्त्यादय इति मूले पश्यन्तु। अन्त्यादयः पञ्चैतेन तिङ्विषयाः इति काश्यपः इति इत्यस्ति। अन्ये तु तिङमपि इच्छन्ति। नाम पञ्चके अन्त्यादयः अन्त्य नाम अन्त आदिः येषाम् अथवा अति आदिः येषां तत्र अन्तस्यादयः नैव नैव अन्तत् मूले किमुक्तम् अन्तत्यादयः। व्याख्याता किं कथयति अन्तत्यादयः। ओहो अन्तति आदयः नाम अन्तति आदिः येषां ते अन्तत्यादयः नाम अन्तति नाम अतिधातोः स्थिपानिर्देशः अयमुच्यमानः वर्तते। अन्तति अन्ततः अन्तन्ति इति रूपाणि यस्य दृष्टानि। ततः आरभ्य पञ्च एते धातवः कति जाताः एते अति अदि एवं किल। ततः इदि त्रीणि भिदि बिदि चत्वारि गडि पञ्च एते न तिङ्विषयाः इति काश्यपः। नाम तत्र काश्यपाचार्यः कथयति एते पञ्चधातवः तिङ्विषयाः न सन्ति नाम तिङन् नार्हन्ति इति भावः। तदेव व्याख्याता कथयति अतिबन्धने इति परमेश्वर्ये बिदि अवयवे गडिवदनैकदेशे इति पञ्चधातवः तिङ्प्रत्ययो न भवन्ति इति काश्यपमतमित्यर्थः। क्षन्तव्यः तिङ्प्रकृतयो न भवन्ति। प्रत्ययो इति न तिङ्प्रकृतयो न भवन्ति। तिङ्प्रकृतिः येषां नैव तिङ्प्रकृतिः तु न भवत्येव खलु। तिङ्प्रकृतयः न भवन्ति। तर्हि तिङे प्रकृतयः इति चतुर्थ्यर्थे बहुव्रीहिः वक्तव्यः। नाम तिङ्प्रत्ययाय प्रकृतिभूताः एते चत्वारः धातवः न भवन्ति इति काश्यपमतं नाम काश्यपाचार्यः तथा अभिप्रैति इति भावः।
नाम एतेभ्यः नामधातूनामेव निर्माणं करिष्यते। तिङन्तपदानां तु निर्माणम् अथवा तिङन्तपदानां सिद्ध्यर्थम् एते चत्वारः धातवः नैव प्रयुज्यन्ते इति काश्यपाचार्यः कथयति। व्याख्याता अग्रे इङ्गितं करोति अन्य इति। तत्र मूले एव दृश्यते खलु किम् अन्ये तु तिङमपि इच्छन्ति इति। अन्ये केचन आचार्याः तु तिङन्तमपि इच्छन्ति तदेव कथयति। काश्यपात् अन्ये मुनयः नाम काश्यपमुनिः अथवा काश्यपाचार्यः यः वर्तते तस्मात् अन्ये ये मुनयः वर्तन्ते ते तिङमपि एभ्यः इच्छन्ति। नाम ते तु तिङमपि नाम तिङन्तानि अपि रूपाणि एतेषां धातूनां भवन्ति इति कथयन्ति। अतः व्याख्याता तत्र तिङन्तत्वेन एव नाम ग्रन्थकारः तत्र तिङन्तत्वेन एव तत्र क्रियापदानां निर्देशं मूले तत्र बिन्दति गण्डति इत्यादीनां क्रियापदानां निर्देशं दत्तवान् अथवा उदाहरणत्वेन तिङन्तानि क्रियापदानि एव स्वीकृतवान् इति भावः। सम्यक्। इदानीं तत्र अस्माभिः गड धातोः सर्वाणि रूपाणि दृष्टानि। अग्रे यः धातुः अस्ति पठ्यमानः तद्धातुविषये अधुना किञ्चित् पठामः। अग्रे अस्ति व्याख्याता कथयति णिदिति मूले उक्तं णिदिकुत्सायाम् इति। अत्र तदेव कथयति निन्दति प्रणिन्दति इति रूपद्वयं दत्तवान्। कथयति उपसर्गादसमासेऽपि णत्वम् इति णत्वविषये, परन्तु णत्वविचाराभावपक्षे अयं णोपदेशः धातुः। अतः धात्वादेः णोनः नाम णकारस्य स्थाने नकारः भवति इति भावः। अतः तत्र निन्दति निन्दतः निन्दन्ति इदित्वा नुमागमः अपि स्मर्तव्यः। निन्दति निन्दतः निन्दन्ति निन्दसि निन्दथः निन्दथ निन्दामि निन्दावः निन्दामः एवं रूपाणि। ततः तत्र प्रणिन्दति तत्र कथयति उपसर्गादसमासेऽपि इति णत्वम् एवं खलु। उपसर्गादसमासेऽपि णोपदेशस्य एवं यतोहि अत्र धातोः नि अस्ति उपसर्गस्य नि नास्ति इति अवधानं कर्तव्यम्। अन्यथा तु तत्र नेरगदनदपद परन्तु तत्र अयं धातुः न पठितः इति अपि अस्ति। अस्तु। ततश्च उपसर्गे तत्र यत्र यत्र उपसर्गः अस्ति निमित्तत्वं लभ्यते तत्र तु णत्वं कर्तव्यं भवतु। नाम अग्रे उच्यते टुनदि इति धातुः वर्तते, परन्तु ततः पूर्वम् अस्य धातोः अन्यानि रूपाणि अपि वदामः। कथं कुत्सार्थकः अयं धातुः निन्दति निन्दतः निन्दन्ति निन्दसि निन्दथः निन्दथ निन्दामि निन्दावः निन्दामः। लिट् निनिन्द निनिन्दतुः निनिन्दुः निनिन्दिथ निनिन्दथुः निनिन्द निनिन्द निनिन्दिव निनिन्दिम। सम्यक्। ततः लुट् निन्दिता निन्दितारो निन्दितारः निन्दितासि निन्दितास्थः निन्दितास्थ निन्दितास्मि निन्दितास्वः निन्दितास्मः। दृट् निन्दिष्यति निन्दिष्यतः निन्दिष्यन्ति निन्दिष्यसि निन्दिष्यथः निन्दिष्यथः निन्दिष्यामि निन्दिष्यावः निन्दिष्यामः। ततः अग्रे लोट् निन्दतु निन्दतां निन्दतु निन्दतात् निन्दतां निन्दन्तु निन्दतात् निन्दतं निन्दत निन्दानि निन्दावः निन्दामः निन्दाव निन्दाम लोटुलङ्गमत् अतः नित्यङ्गितः सलोपः। अस्तु। ततः लङ् अनिन्दत् अनिन्दताम् अनिन्दन् अनिन्दः अनिन्दतम् अनिन्दत अनिन्दम् अनिन्दाव अनिन्दाम। विधिलिङ् निन्देत् निन्देतां निन्देयुः निन्देः निन्देतं निन्देत निन्देयं निन्देव निन्देम। आशीर्लिङ् निन्द्यात् निन्द्यास्तां निन्द्यासो निन्द्याः निन्द्यास्तं निन्द्यास्त निन्द्यासं निन्द्यास्व निन्द्यास्म।
लुङ् अनिन्दिष्ट अनिन्दिष्ट अनिन् एवम् एकवचने अनिन्दीत् इति अनिन्दीत् अनिन्दिष्टाम् अनिन्दिषुः एवं खलु अनिन्दिष्ट अनिन्दिष्टा अनिन्दीः अनिन्दिष्टम् अनिन्दिष्ट अनिन्दिषम् अनिन्दिष्व अनिन्दिष्म लृङि अनिन्दिष्यत् अनिन्दिष्यताम् अनिन्दिष्यन् अनिन्दिष्यः अनिन्दिष्यतम् अनिन्दिष्यत अनिन्दिष्यम् अनिन्दिष्याव अनिन्दिष्याम इति णिदि धातोः रूपाणि अग्रे टुनदीति मूले उक्तम् टुनदि स्मृद्धौ कथयति स्मृद्धिः प्रजापश्वादिसम्पत्तिः समृद्धिः एवं खलु समीचीना रिद्धिः अथवा सम्यक् रिद्धिः समृद्धिः प्रजापश्वादिसम्पत्तिः समृद्धिः इत्युच्यते अव्ययं विभक्तिसमीपसमृद्धिः तत्रापि अयम् अर्थः दृष्टः खलु अतः तस्मिन् अर्थे अयं भवति तत्र धातुः तत्र अग्रे उच्यते आदिः सूत्रमस्ति अग्रे टु नदी इत्यत्र टु इत्यस्य इतसंज्ञा विधायकं सूत्रम् इतसंज्ञा प्रकरणस्थं प्रथमाध्यायस्य तृतीयपादस्य च आरम्भे एव इतसंज्ञा प्रकरणं भवति इति च वयं जानीमः सूत्रं वर्तते आदिर्टुडवः इति सम्यक् सूत्रे प्रथमं पदं वर्तते आदिः अग्रे द्वितीयं पदं भवति ङीटुडवः इति आदिः इति प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं भवति ङीटुडवः इति प्रथमाविभक्तेः बहुवचनान्तं भवति तत्र ङिश्च टुश्च डुश्च ङीटुडवः इति इतरेतरयोगद्वन्द्वसमासो भवति व्याख्याता कथयति भूवादयो धातवः इत्यस्मात् धातवः इत्यनुवृत्तं षष्ठ्या विपरिणम्यते नाम षष्ठ्यन्ततया अत्र अनुवर्तनं भवति इति भावः उपदेशे जनुनासिक इत्यस्मात् उपदेश इति च अनुवर्तते आदिरिति इदिति च बहुत्वे एकवचनं बहुत्वार्थे एकवचनं प्रयुक्तं वर्तते अथवा बहुत्वाभिप्रायकम् एकवचनं तदाह उपदेश इति मूले सूत्रार्थः द्रष्टव्यः उपदेशे धातोः आद्याः एते इतः स्युः एते के ङि टु डु यदि उपदेशावस्थायां धातोः आदौ एते पठिताः वर्तन्ते तर्हि एतेषाम् इतसंज्ञा भवति इति भावः व्याख्याता कथयति ट्वित्करणं ट्वितोऽथुच् इत्येतदर्थम् एवं खलु अग्रे पठिष्यते तत्र ट्विद्भ्यः धातुभ्यः अथुच इति प्रत्ययः भवतु भावात् भावे यथा टुवेप्र इति धातोः वेपथुः इति अथुच् प्रत्ययः सति वेपथुः इति रूपं सिद्ध्यति अतः अथुचः लाभार्थं धातूनां ट्वित्करणं तदग्रे ट्वितोऽथुच् इति सूत्रपठनवेलायां स्फुटीभविष्यति कृदन्तेषु सम्यक् तद्वत् द्वित्करणं कुतः इत्यपि खलु वक्तव्यं डु इत्यस्य इतसंज्ञा कुतः क्रियते इति चेत् द्वितः क्त्रिः इति एकं सूत्रम् अग्रे पठिष्यते तद्वै कृदन्तेषु पठिष्यते द्वितः सन्ति धातुः तेभ्यः क्त्रिप्रत्ययः भवति यथा पच धातोः क्त्रिप्रत्ययः पक्त्रि इति रूपं सिद्धं भवति पक्त्रिः इति तत्सर्वम् अग्रे पठिष्यते अतः द्वित्करणस्यापि प्रयोजनानि सन्ति तानि अग्रे उदाहरणमुखेन अग्रिमेषु प्रकरणेषु स्फुटीभविष्यन्ति अस्तु सद्यः ङित्करणस्य प्रयोजनम् अत्र उपस्थितं वर्तते इति कृत्वा अत्रैव इदं सूत्रं पठितम् एवं खलु कुतः इति चेत् नैव ट्वित्करणस्य प्रयोजनं
ट्वित्करणं ट्वितोथुच् इत्येतदर्थम्। अस्तु अस्तु अस्तु। तदेव अत्र टु नदी इत्यपि धातुः स्वीकर्तुं शक्यते। अत्रापि टु इत्यस्य इतिसंज्ञा आदिनि टुडवः इत्यनेन क्रियते। आम्। तर्हि ञित्करणस्य किं प्रयोजनम् इत्यपि खलु विचारणीयं। ञित्करणस्य प्रयोजनं ञीतः क्तः इत्यादि सूत्रपठनसमये स्फुटीभविष्यति। भवतु नाम। अग्रे नन्दति धातुः टु नदी, टु इत्यस्य इतिसंज्ञा नदी इति अवशिष्यते। इदित्वात् इकारस्यापि लोपः भवति, इदित्वात् च नुं भवति इदितो नुं धातुः इत्यनेन तदेव कथयन्नस्ति। इदित्वान्नुं तर्हि नन्दी नन्द इति धातुः सम्पन्नः सम्यक् मूले नन्दतीति रूपं प्रदत्तम्। नन्दति नन्दतः नन्दन्ति नन्दसि नन्दथः नन्दथः नन्दामि नन्दावः नन्दामः। ननन्दः ननन्दतुः ननन्दुः एवं किल। ननन्दिथः ननन्दथुः ननन्द ननन्द ननन्दिव ननन्दिमा। लुट् नन्दिता नन्दितारो नन्दितारः नन्दितासि नन्दितास्थः नन्दितास्थः नन्दितास्मि नन्दितास्वः नन्दितास्मः। लृट् नन्दिष्यति नन्दिष्यतः नन्दिष्यन्ति नन्दिष्यसि नन्दिष्यथः नन्दिष्यथ नन्दिष्यामि नन्दिष्यावः नन्दिष्यामः। सम्यक्। ततः लोट् लकारः खलु। नन्दतु नन्दतात नन्दतां नन्दता नन्दन्तु नन्दतु नन्दतात नन्दतां नन्दन्तु नन्दनन्दतं नैव नन्दनन्दतात नन्दतं नन्दता नन्दानि नन्दाव नन्दाम। लङ् अनन्दत् अनन्देताम् अनन्दत् अनन्दताम् अनन्दन् अनन्दः अनन्दतम् अनन्दत अनन्दम् अनन्दताम् अनन्दम् अनन्दाव अनन्दाम। विधिलिङ् नन्देत नन्देतां नन्देयुः नन्देः नन्देतं नन्देत नन्देयं नन्देव नन्देम। आशीर्लिङ् नन्द्यात् नन्द्यास्ताम्। आशीर्लिङ्गः विषये कथयति व्याख्याता। इदित्वादिति मूले उक्तं खलु। इदित्वान्न लोपो न कथयति। आशीर्लिङ्गि आसुडः कित्वे अपि इदित्वात् अनिदिताम् इति न लोपो न इत्यर्थः। अयं च विचारः पूर्वमपि इदितां विषये उक्तः वर्तते। पुनः स्मारयन्नस्ति। नन्द्यात् इति कथयति। अन्त्यात् इत्यस्याप्युपलक्षणं नाम अति अदि इति धातोः अन्त्यात् अन्त्यात् इत्येव रूपं भवति। तानि च अस्माभिः उक्तानि एव पूर्वमेव। अस्तु। आं तर्हि आशीर्लिङ्गे कथं नन्द्यात् नन्द्यास्तां नन्द्यासुः नन्द्याः नन्द्यासं नन्द्यास्त नन्द्यासं नन्द्यास्व नन्द्यास्म। सम्यक्। च्यदि अग्रे धातुः वर्तते च्यदि खलु। च्यदि आह्लादे इति कथयति। इदित्वान्नुम् इत्याह चन्दति इति। सम्यक्। मूले लटः रूपं प्रदत्तं वर्तते। चन्दति चन्दतः चन्दन्ति चन्दसि चन्दतः चन्दतः चन्दामि चन्दावः चन्दामः। लिटः रूपं प्रदत्तं वर्तते। मूले चचन्द चचन्द चचन्दतुः चचन्दुः चचन्द चचन्दिथः चचन्दथुः चचन्द चचन्द चचन्दिव चचन्दिम। लुट् चन्दिता चन्दितारौ चन्दितारः चन्दितासि चन्दितास्थः चन्दितास्थ चन्दितास्मि चन्दितास्वः चन्दितास्मः। लृट् चन्दिष्यति चन्दिष्यतः चन्दिष्यन्ति चन्दिष्यसि चन्दिष्यथः चन्दिष्यथः चन्दिष्यामि चन्दिष्यावः चन्दिष्यामः। सम्यक्। आम् अग्रे लोट् चन्दतां चन्दतु चन्दतां चन्दतु चन्दतात् चन्दतां चन्दन्तु चन्द चन्दतात् चन्दत्तं चन्दत चन्दानि चन्दाव चन्दाम। रङ् अचन्दत् अचन्दताम् अचन्दन् अचन्दः अचन्दतम् अचन्दत अचन्दम् अचन्दाव अचन्दाम। विधिनि चन्देत् चन्देतां चन्देयुः चन्देः चन्देतं चन्देत चन्देयं चन्देव चन्देम। आशीर्लिङ् चन्द्यात् चन्द्यास्तां चन्द्यासुः चन्द्याः चन्द्यास्तं चन्द्यास्त चन्द्यासं चन्द्यास्व चन्द्यास्म। सम्यक्। लुङि
अचन्दीत् अचन्दिष्टाम् अचन्दिषुः अचन्दीः अचन्दिष्टम् अचन्दिषत अचन्दिषम् अचन्दिष्व अचन्दिष्म लृङि अचन्दिष्यत् अचन्दिष्यताम् अचन्दिषन् अचन्दिष्यः अचन्दिष्यतम् अचन्दिष्यत अचन्दिष्यम् अचन्दिष्याव अचन्दिष्याम। सम्यक्। इतः पूर्वं चद् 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 नैव अस्य नदी धातोः रूपाणि दृष्टानि खलु। चन्दि चदि इत्यस्य दृष्टानि। अधुना अग्रे किमस्ति त्रदि त्रदि कथयति त्रदि ज्येष्ठायां व्याख्याता कथयति अदुपदहोऽयं नाम त्रद् नाम उपधावर्णः अकारः वर्तते अलोन्त्यात् पूर्व उपधा इति अतः अदुपधः अयं धातुः वर्तते। अतः तत्र कथन रूपाणि कथयति इदित्वान् नुमित्या इत्याह त्रन्दति इति चेष्टार्थे भवति। त्रन्दति त्रन्दतः त्रन्दन्ति त्रन्दसि त्रन्दथः त्रन्दथः त्रन्दामि त्रन्दावः त्रन्दामः। आशीर्लिङ् नैव लिटः रूपं मूले प्रदत्तं वर्तते तत्त्रन्द नाम तदेव हलादिशेषादिकं कृत्वा तत्त्रन्द तत्त्रन्दतुः तत्त्रन्दुः तत्त्रन्दिथ तत्त्रन्दथुः तत्त्रन्द तत्त्रन्द तत्त्रन्दिव तत्त्रन्दिम लुटि तन्द्रिता तन्द्रितारौ तन्द्रितारः तन्द्रितासि तन्द्रितास्थः तन्द्रितास्थः तन्द्रितास्मि तन्द्रितास्वः तन्द्रितास्मः एवं खलु। ततः तन्द्र इति धातुः खलु। लृटि तन्द्रिष्यति तन्द्रिष्यतः तन्द्रिष्यन्ति तन्द्रिष्यसि तन्द्रिष्यथः तन्द्रिष्यथ तन्द्रिष्यामि तन्द्रिष्यावः तन्द्रिष्यामः लोट् तन्द्रतु तन्द्रतात तन्द्रतां तन्द्रन्तु तन्द्रतन्द्रतात् तन्द्रतं तन्द्रत तन्द्राणि तन्द्राव तन्द्रामः तन्द्राणि अणत्वं भविष्यति एवं खलु। तन्द्राणि तन्द्राव तन्द्राम लङ् अतन्द्रत् अतन्द्रताम् अतन्द्रन् अतन्द्रः अतन्द्रतम् अतन्द्र अतन्द्राणि अतन्द्रम् अतन्द्राव अतन्द्राम। सम्यक्। लिङ् तन्द्रेत तन्द्रेतां तन्द्रेयुः तन्द्रेः तन्द्रेतं तन्द्रेत तन्द्रेयं तन्द्रेव तन्द्रेम। आशीर्लिङ् तन्द्रया तन्द्रयास्तां तन्द्रयासुः तन्द्रयाः तन्द्रयास्तं तन्द्रयास्त तन्द्रयासं तन्द्रयास्व तन्द्रयास्म। सम्यक्। आशीर्लिङ् जातः तदनन्तरं प्रकृते कः लकारः लुङ् अतन्द्रीत् अतन्द्रिष्टाम् अतन्द्रिषुः अतन्द्रीः अतन्द्रिष्टम् अतन्द्रिष्टा अतन्द्रीः पुनः वदामि अतन्द्रीत् अतन्द्रिष्टाम् अतन्द्रिषुः अतन्द्रीः अतन्द्रिष्टम् अतन्द्रिष्ट अतन्द्रिषम् अतन्द्रिष्व अतन्द्रिष्म लृङ् कथं लृङि अतन्द्रिष्यत् अतन्द्रिष्यताम् अतन्द्रिष्यन् अतन्द्रिषः अतन्द्रिष्यतम् अतन्द्रिष्यत अतन्द्रिष्यम् अतन्द्रिष्याव अतन्द्रिष्याम। सम्यक्। इति त्रदि धातोः रूपाणि। अग्रे कथयति व्याख्याता क्रदि क्लदीति मूले पश्यामः। मूले तु त्रदि इति धातोः अनन्तरं सत्यं क्रदि नैव क्रदि इतः पूर्वं कदि इत्यपि अस्ति खलु। तत् कुतः न वदति भोः। त्रदि इति धातोः अनन्तरं कदि क्रदि क्लदि आह्वाने रोदने च इति त्रयः धातवः पठिताः वर्तन्ते। व्याख्याता कथयति क्रदि क्लदीति अदुपधौ न व्याख्याता कदि धातोः विषयेन कथयन्नस्ति। क्रदि क्लदि इति धातुद्वयस्य विषये कथयन्नस्ति। नाम अदुपधौ स्तः नाम इकारस्य इति संज्ञा भवति इति भावः। तर्हि आह्वाने रोदने च आह्वानार्थे अपि भवति रोदनार्थे अपि एतद् धातुत्रयं भवति इति भावः। सम्यक्। अस्तु तर्हि एकैकस्यापि रूपाणि वक्तव्यानि सन्ति। सम्यक्।
अस्तु, प्रथमः कदि, तस्य रूपं लिटि एव दत्तमस्ति चकन्द, परन्तु वयं तु सर्वाणि रूपाणि वदिष्यामः। एवमेव धातुत्रयस्यापि लिटि एकमेकं रूपं मूले दत्तं वर्तते, चकन्द, चक्रन्द, चक्लन्द इति, परन्तु वयं तु एकैकस्यापि सर्वाणि रूपाणि वदिष्यामः। अस्तु, कदि, कन्दति, कन्दतः, कन्दन्ति, कन्दसि, कन्दथः, कन्दथः, कन्दामि, कन्दावः, कन्दामः। लिट्, चकन्द, चकन्दतुः, चकन्दुः, चकन्दिथ, चकन्दथुः, चकन्द, चकन्द, चकन्दिव, चकन्दिम। ततः तत्र लुट्, कन्दिता, कन्दितारो, कन्दितारः, कन्दितासि, कन्दितास्थः, कन्दितास्थः, कन्दितास्मि, कन्दितास्वः, कन्दितास्मः। लृट्, कन्दिष्यति, कन्दिष्यतः, कन्दिष्यन्ति, कन्दिष्यसि, कन्दिष्यथः, कन्दिष्यथः, कन्दिष्यामि, कन्दिष्यावः, कन्दिष्यामः। लोट्, कन्दतु, कन्दतात्, कन्दतां, कन्दन्तु, कन्द, कन्दतात्, कन्दतं, कन्दत, कन्दानि, कन्दाव, कन्दाम। लङ्, अकन्दत्, अकन्दताम्, अकन्दन्, अकन्दः, अकन्दतम्, अकन्दत, अकन्दम्, अकन्दाव, अकन्दाम। ततः लिङ्, कन्देत्, कन्देतां, कन्देयुः, कन्देः, कन्देतं, कन्देत, कन्देयं, कन्देव, कन्देम। आशीर्लिङ्, कन्द्यात्, कन्द्यास्तां, कन्द्यासुः, कन्द्याः, कन्द्यास्तं, कन्द्यास्त, कन्द्यासं, कन्द्यास्व, कन्द्यास्म। ततः लुङ्, अकन्दीत्, अकन्दिष्टाम्, अकन्दिषुः, अकन्दीः, अकन्दिष्टम्, अकन्दिष्ट, अकन्दिषम्, अकन्दिष्व, अकन्दिष्म। लृङ्, अकन्दिष्यत्, अकन्दिष्यताम्, अकन्दिष्यता, अकन्दिष्यम्, पुनः वदामि, अकन्दिष्यत्, अकन्दिष्यताम्, अकन्दिष्यन्, अकन्दिष्यः, अकन्दिष्यताम्, अकन्दिष्यता, अकन्दिष्यतम्, अकन्दिष्यत, अकन्दिष्यम्, अकन्दिष्याव, अकन्दिष्याम। सम्यक्। ततः क्रदि धातोः कथं रूपाणि? क्रन्दति, क्रन्दतः, क्रन्दन्ति, क्रन्दसि, क्रन्दथः, क्रन्दथः, क्रन्दामि, क्रन्दावः, क्रन्दाम। सम्यक्। मध्यमपुरुषे क्रन्द, नैव, लिटि, लिटि। चक्रन्द, चक्रन्द, चक्रन्दतुः, चक्रन्दुः, चक्रन्दिथ, चक्रन्दथुः, चक्रन्दुः, चक्रन्द, मध्यमपुरुषस्य बहुवचने चक्रन्द, उत्तमपुरुषे चक्रन्द, चक्रन्दिव, चक्रन्दिम। लोट्, क्रन्द, क्रन्दिता, क्रन्दितारो, क्षन्तभ्यः लुट्, लोटन, लुट्, क्रन्दिता, क्रन्दितारो, क्रन्दितारः, क्रन्दितासि, क्रन्दितास्थः, क्रन्दितास्थः, क्रन्दितास्मि, क्रन्दितास्वः, क्रन्दितास्मः। ततः लृट्, क्रन्दिष्यति, क्रन्दिष्यतः, क्रन्दिष्यन्ति, क्रन्दिष्यसि, क्रन्दिष्यथः, क्रन्दिष्यथः, क्रन्दिष्यामि, क्रन्दिष्यावः, क्रन्दिष्यामः। ततः लोट्, क्रन्दतु, क्रन्दतात्, क्रन्दतां, क्रन्दन्तु, क्रन्द, क्रन्दतात्, क्रन्दतं, क्रन्दत, क्रन्दानि, क्रन्दावः, क्रन्दामः, क्रन्दाव, क्रन्दाम। नित्यङ्गितः सलोपः। ततः अग्रे तत्र लङ्, अक्रन्दत्, अक्रन्दताम्, अक्रन्दन्, अक्रन्दः, अक्रन्दतम्, अक्रन्दत, अक्रन्दम्, अक्रन्दाव, अक्रन्दाम। ततः विधिलिङ्, क्रन्देत्, क्रन्देतां, क्रन्देयुः, क्रन्देः, क्रन्देतं, क्रन्देत, क्रन्देयं, क्रन्देव, क्रन्देम। आशीर्लिङ्, क्रन्द्यात्, क्रन्द्यास्तां, क्रन्द्यासु, क्रन्द्याः, क्रन्द्यास्तं, क्रन्द्यास्त, क्रन्द्यासं, क्रन्द्यास्वः, क्रन्द्यास्व, क्रन्द्यास्म। नित्यङ्गितः सलोपः। अस्तु। ततः लुङ्, एवं खलु? अक्रन्दीत्, अक्रन्दिष्टाम्, अक्रन्दिषुः, अक्रन्दीः, अक्रन्दिष्टम्, अक्रन्दिष्ट, अक्रन्दिषम्, अक्रन्दिष्व, अक्रन्दिष्म। लृङ्, अक्रन्दिष्यत्, अक्रन्दिष्यताम्, अक्रन्दिष्यन्, अक्रन्दिष्यः, अक्रन्दिष्यतम्, अक्रन्दिष्यत, अक्रन्दिष्यम्, अक्रन्दिष्याव, अक्रन्दिष्याम। सम्यक्। अग्रे क्लदि, क्रदि एतदनन्तरं क्लदि। तस्य कथं रूपाणि? क्लन्दति, एवं खलु? क्लन्दति, क्लन्दतः, क्लन्दन्ति, क्लन्दसि, क्लन्दथः, क्लन्दथः, क्लन्दामि, क्लन्दावः, क्लन्दामः। लिटि चक्लन्द, सम्यक्, रादिशेषादिकं कृत्वा।
चक्लन्द चक्लन्दतुः चक्लन्दुः चक्लन्दिथ चक्लन्दथुः नैव सम्यक् चक्लन्दथुः चक्लन्दः चक्लन्द चक्लन्दिव चक्लन्दिम लुट् क्लन्दिता क्लन्दितारौ क्लन्दितारः क्लन्दितासि क्लन्दितास्थः क्लन्दितास्थः क्लन्दितास्मि क्लन्दितास्वः क्लन्दितास्मः ततः तत्र लृट् क्लन्दिष्यति क्लन्दिष्यतः क्लन्दिष्यन्ति क्लन्दिष्यसि क्लन्दिष्यथः क्लन्दिष्यथः क्लन्दिष्यामि क्लन्दिष्यावः क्लन्दिष्यामः सम्यक् तदनन्तरं लोट् क्लन्दतु क्लन्दतात् क्लन्दतां क्लन्दन्तु क्लन्द एवं क्लन्द क्लन्दतं क्लन्द क्लन्दतात् क्लन्दतं क्लन्दत क्लन्दानि क्लन्दाव क्लन्दाम सम्यक् ततः अग्रे लङ् अक्लन्दत् अक्लन्दताम् अक्लन्दन् अक्लन्दः अक्लन्दतम् अक्लन्दत अक्लन्दम् अक्लन्दाव अक्लन्दाम एवं खलु मध्यमपुरुषे अक्लन्दः अक्लन्दतम् अक्लन्दत इति सम्यगेव खलु मया उक्तम् अस्तु इदानीं विधिलिङ्गलकार आशीलिङ्ग न विधिलिङ्ग क्लन्देत् क्लन्देतां क्लन्देयुः क्लन्देः क्लन्देतं क्लन्देत क्लन्देयं क्लन्देव क्लन्देम सम्यक् लुङ् अक्लन्दीत् अक्लन्दिष्टाम् अक्लन्दिषुः अक्लन्दीः अक्लन्दिष्टम् अक्लन्दिष्ट अक्लन्दिषम् अक्लन्दिष्व अक्लन्दिष्म इदानीम् आशीर्लिङ्गि कथं नैव अन्तिमः लुङः अनन्तरं लृङ् अक्लन्दिष्यत् अक्लन्दिष्यताम् अक्लन्दिष्यन् अक्लन्दिष्यः अक्लन्दिष्यतम् अक्लन्दिष्यत अक्लन्दिष्यम् अक्लन्दिष्याव अक्लन्दिष्याम एवं लिङ्लकारे रूपाणि भवन्ति सम्यक् इदानीम् अग्रे व्याख्याता कथयति क्लिदि परिदेवने मूले उच्यते क्लिदि परिदेवने किं नाम परिदेवनं कष्टं दुःखम् इति खलु तत्र परिदेवनार्थः पूर्वमपि क्वचित् कस्यचित् धातोः आगतः वा इति स्मरामि अथवा अन्यविध एव स्मरणं मम जायमानम् अस्ति वा इति परिदेवनं नाम विलापः इति उच्यते अस्तु तर्हि विलापकरणार्थे अयं धातुः सम्यक् आम् तत्र कथयति अनुदात्तेत्सु तस्य इह पाठः परस्मैपदार्थः आमाम् अयं धातुः पूर्वं पठितः अस्ति भोः नाम अनुदात्तेत्वात् आत्मनेपदे अयं धातुः पठितः क्लिन्दते क्लिन्दाते क्लिन्दते क्लिन्देते क्लिन्दन्ते क्लिन्दसे इत्यादीनि रूपाणि खलु साधितानि परन्तु परस्मैपदी अपि अयं धातुः भवतु एतदर्थं तस्य अत्र पाठः कृतः वर्तते तद् कथयन् अस्ति व्याख्याता किम् अनुदात्तेत्सु पठितस्य इह पाठः परस्मैपदार्थः तदेव धातुः क्वचित् पठितः इति स्मर्यमाणं वर्तते इति कृत्वा अस्य स्मरणम् अभूत् सम्यक् परस्मैपदार्थः अत्र धातुः अयं पठितः वर्तते तर्हि कथं रूपाणि क्लिन्दति क्लिन्दतः क्लिन्दन्ति क्लिन्दसि क्लिन्दतः क्लिन्दतः क्लिन्दामि क्लिन्दावः क्लिन्दामः लिट्लकारे चिक्लिन्द नाम तदेव हरादिशेषादिकं कृत्वा चिक्लिन्द चिक्लिन्दतुः चिक्लिन्दुः चिक्लिन्दिथ चिक्लिन्दथुः चिक्लिन्द चिक्लिन्द चिक्लिन्दिव चिक्लिन्दिम लुट् क्लिन्दिता क्लिन्दितारौ क्लिन्दितारः क्लिन्दितासि क्लिन्दितास्थः क्लिन्दितास्थः क्लिन्दितास्मि क्लिन्दितास्वः क्लिन्दितास्मिन् लृट् क्लिन्दिष्यति क्लिन्दिष्यतः क्लिन्दिष्यन्ति क्लिन्दिष्यसि क्लिन्दिष्यथः क्लिन्दिष्यथः क्लिन्दिष्यामि क्लिन्दिष्यावः क्लिन्दिष्यामः लोट् क्लिन्दतु क्लिन्दतात् क्लिन्दतां क्लिन्दन्तु क्लिन्द क्लिन्दतात् क्लिन्दतं क्लिन्दत क्लिन्दानि क्लिन्दावः क्लिन्दामः लङ् अक्लिन्दत् अक्लिन्दताम् अक्लिन्दन् अक्लिन्दः अक्लिन्दतम् अक्लिन्दत अक्लिन्दम् अक्लिन्दाव अक्लिन्दाम लिङ् क्लिन्देत् क्लिन्देतां क्लिन्देयुः क्लिन्देः क्लिन्देतं क्लिन्देत क्लिन्देयं क्लिन्देव क्लिन्देम
आशीर्लिङ् क्लिन्द्यात् क्लिन्द्यास्तां क्लिन्द्यासु क्लिन्द्याः क्लिन्द्यास्तं क्लिन्द्यास्तक्लिन्द्यासं क्लिन्द्यास्व विधि लुङ् अक्लिन्दीत् अक्लिन्दिष्टाम् अक्लिन्दिषुः अक्लिन्दीः अक्लिन्दिष्टम् अक्लिन्दिष्ट अक्लिन्दिषम् अक्लिन्दिष्व अक्लिन्दिष्म लृङ् अक्लिन्दिष्यत् अक्लिन्दिष्यताम् अक्लिन्दिष्यन् अक्लिन्दिष्यः अक्लिन्दिष्यतम् अक्लिन्दिष्यत अक्लिन्दिष्यम् अक्लिन्दिष्याव अक्लिन्दिष्याम इति च लृङ्लकारे रूपाणि भवन्ति। सम्यक्। इतः अग्रे ये सन्ति धातुः यः अस्ति तं धातुम् अग्रे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च निर्गुण्यैर्महर्षिभिरहर्दिवन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। एवञ्च अस्माकं क्रमे भ्वादिप्रकरणस्यास्य अयं चतुष्षष्टितमः पाठः अपि सम्पन्नः भवति। नमो नमः।